एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्। एह्येहि भगवन् ब्रह्मन् प्रजाकर्ता प्रजापते प्रगृह्णीव बलिं च इमम् आपत्यां रक्ष गर्भिणीम्। अश्विनी देवदेवेशौ प्रगृह्णीतं बलिं द्विमम् सापत्यां गर्भिणीं च इमं च रक्षतां पूजयानया। रुद्राश्च 11 प्रोक्ता प्रगृह्णन्तु बलिं द्विमम् युष्माकं प्रीतये वृतं नित्यं रक्षत गर्भिणीम्। आदित्य 12 प्रोक्ता प्रगृह्णीत्वं बलिं द्विमम् युष्माकं तेजसां वृद्ध्य नित्यं रक्षत गर्भिणीम्।